इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः लुआण्डा नगरे स्वकीयेन अंगोला देशस्य समकक्षेण जोआओ लोरेंको इत्यमुना सह द्विपक्षीयां वार्ताम् अकरोत्। प्रधानमन्त्री नरेन्द्रमोदी अद्य उत्तराखण्डे 8,000,00,000-रूप्यकाणाम् अनेक विकासपरियोजनानाम् आधारशिलां स्थापितवान्। बिहार विधानसभा निर्वाचनस्य द्वितीयान्तिमचरणाय प्रचाराभियानम् अद्य सायं समाप्तिमेष्यति। राष्ट्रीय स्वयंसेवक संघस्य सरसंघचालकः मोहन भागवतः प्रोक्तवान् यत् तस्य संस्था समाजे विभाजन व्यवस्थां समाप्तुं सम्पर्ककार्यक्रमान् आरभ्य सामाजिक सौहार्दस्य कृते कार्यं करिष्यति। अपि च भारतीय वायुसेनायाः पूर्वीय वायुविभागेन अद्य स्वस्य 93तमस्य वार्षिकोत्सवस्य उपलक्ष्ये गुवाहाटी नगरे ब्रह्मपुत्रनद्याः उपरि एकं भव्यं विमानप्रदर्शनं कृतम्। अथ वार्ताः विस्तरेण। राष्ट्रपति पदासीना द्रौपदी मुर्मुः लुआण्डा नगरे स्वकीयेन अंगोला देशस्य समकक्षेण जोआओ लोरेंको इत्यमुना सह द्विपक्षीयां वार्ताम् अकरोत्। इतः पूर्वम् आगमनकाले लुआण्डा स्थित राष्ट्रपति भवने तस्याः भव्यं स्वागतं सञ्जातम्। द्वावपि नेतारौ भारत अंगोला देशयोः बहुविध सहभागितां दृढीकर्तुं व्यापक वार्ताम् अकुरुताम्। चर्चावधौ राष्ट्रपतिः मुर्मुः विभिन्नेषु क्षेत्रेषु सहयोगवर्धनार्थं बलं प्रायच्छत्। राष्ट्रपतिः बहुषु क्षेत्रेषु भारतस्य विशिष्टविशेषज्ञतां रेखाङ्कितवती। सहैव पारस्परिकविकाससमृद्ध्योः कृते तेषाम् अवसराणां लाभप्राप्तये अंगोलया सह मिलित्वा कार्यं कर्तुं भारतस्य तत्परताम् अपि प्रख्यातवती। अत्रावसरे उभाभ्यामपि पक्षाभ्यां चिह्नितक्षेत्रेषु सहयोगस्य औपचारिकीकरणाय विविधेषु सन्धिज्ञापकेषु हस्ताक्षरं विहितम्। उत्तराखण्डे स्थापनादिवसस्य अद्य रजतजयन्ती समारोहः आमान्यते। अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्रमोदी देहरादूनस्य वन अनुसन्धानसंस्थाने आयोजिते कार्यक्रमे 8,000,00,000-रूप्यकाणाम् अनेक विकासपरियोजनानाम् आधारशिलां स्थापितवान्। एताः परियोजनाः पेयजलं, सिंचनं, तकनीकी शिक्षा, ऊर्जा, नगरविकासः, क्रीडा, कौशलविकासश्च अनेकैः क्षेत्रैः सम्बद्धाः सन्ति। प्रधानमन्त्री श्रीमोदी सस्याधारित योजनायाः अन्तर्गतम् 28,000,000-कृषकाणां वित्तकोषेषु 62,00,00,000-रूप्यकाणां वित्तीयसहायताम् अपि प्रदत्तवान्। अस्मिन् अवसरे प्रधानमन्त्री स्मारक डाक प्रपत्रम् अपि प्रकाशितवान्। समारोहं सम्बोधयता तेन राज्यस्य स्थापनादिवसस्य रजतजयन्ती उत्सवम् आधृत्य उत्तराखण्डस्य जनेभ्यः शुभकामनाः प्रदत्ताः। सः अवदत् यत् उत्तराखण्डः विगतेषु 25 वर्षेषु विभिन्नेषु क्षेत्रेषु महतीं प्रगतिम् अकरोत्। बीते 25 वर्षों की यात्रा के बाद आज उत्तराखंड जिस ऊंचाई पर है उसे देखकर हर उस व्यक्ति का खुश होना स्वाभाविक है जिसने इस खूबसूरत राज्य के निर्माण के लिए संघर्ष किया था। डबल इंजन की भाजपा सरकार उत्तराखंड के सामर्थ्य को नई ऊंचाई देने में जुटी है। श्री मोदी राज्यस्य अप्रयुक्त क्षमतां संवर्धनार्थम् आवश्यकतां सबलं प्रतिपादितवान्। प्रधानमन्त्री प्रोक्तवान् यत् प्रशासनम् उत्तराखण्डस्य विकासाय सततं प्रयासरतो वर्तते। बेहतर कनेक्टिविटी का उत्तराखंड के विकास से गहरा नाता है, इसलिए आज राज्य में 2 लाख करोड़ रुपए से अधिक की परियोजनाओं पर काम चल रहा है। ऋषिकेश कर्णप्रयाग रेल परियोजना प्रगति पर है। दिल्ली देहरादून एक्सप्रेसवे अब लगभग तैयार है। गौरीकुंड, केदारनाथ और गोविंदघाट हेमकुंड साहब रोपवे का शिलान्यास हो चुका है। ये परियोजनाएं उत्तराखंड में विकास को नई गति दे रही हैं। इतः पूर्वं प्रधानमन्त्री नरेन्द्रमोदी एकां प्रदर्शिनीम् अवलोकितवान्। सममेव हितधारकैः सह परिचर्चाम् अपि विहितवान्। उत्तराखण्डः अद्य स्वस्य स्थापनायाः रजतोत्सवम् आचरति। 2000तमे वर्षे अस्मिन्नेव दिने उत्तराखण्डः भारतगणराज्यस्य 27तमे राज्यस्वरूपे संस्थापितः आसीत्। राष्ट्रपतिः द्रौपदी मुर्मुः, गृहमन्त्री अमित शाह, रक्षामन्त्री राजनाथ सिंह, केन्द्रीय स्वास्थ्यमन्त्री जगत्प्रकाश नड्डा, अन्ये च मन्त्रिणः अपि उत्तराखण्डराज्यस्य स्थापनायाः रजतजयन्त्योपलक्ष्ये जनेभ्यः शुभकामनां प्रदत्तवन्तः। बिहार विधानसभा निर्वाचनस्य द्वितीयान्तिमचरणाय प्रचाराभियानम् अद्य सायं समाप्तिमेष्यति। अस्मिन् चरणे मंगलवासरे 20 जनपदानां 22,100 विधानसभाक्षेत्रेषु मतदानं भविष्यति।
द्वितीयचरणे 3.7 मतदातारः 37,100 महिलाः समेत्य 2,1300 अभ्यर्थिनां निर्वाचनभाग्यं निर्णेष्यन्ति। अद्य निर्वाचनप्रचारस्य अन्तिमे दिने एनडीए संघटस्य महागठबन्धनस्य तथैव अन्येषां दलानां च शीर्षनेतारः निरन्तरं निर्वाचनसभासु पथप्रदर्शनेषु च निरताः सन्ति। कैमूर जनपदे एकां जनसभां सम्बोधयन् जनतादलस्य अध्यक्षः मुख्यमन्त्री नीतीशकुमारः अवदत् यत् तस्य कार्यकाले अत्यन्तदुर्बलतायाः विद्युत्स्थितेः परिष्कारो सञ्जातः। भाजपादलस्य वरिष्ठनेता उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अररिया स्थलस्य सिकटीक्षेत्रे एकां जनसभां सम्बोधयन् उत्कृष्ट रेलवायुसम्पर्कस्य उल्लेखम् अकरोत्। अपरस्मिन् पक्षे महागठबन्धनस्य मुख्यमन्त्रिपदस्य अभ्यर्थी तेजस्वी यादवः कैमूर जनपदे एकां निर्वाचनसभां सम्बोधयन् प्रमाणितवान् यत् तेन स्वस्य 17 मासात्मके अल्पीयसि कार्यकाले युवकेभ्यः 5 लाख सर्वकारीयसेवाः प्रदत्ताः। अत्रान्तरे जनसुराजस्य संस्थापकः प्रशान्त किशोरः पूर्वी चम्पारण जनपदस्य कल्याणपुरक्षेत्रे पथप्रदर्शनं कृतवान्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रीय स्वयंसेवक संघस्य सरसंघचालकः मोहन भागवतः प्रोक्तवान् यत् तस्य संस्था समाजे विभाजन व्यवस्थां समाप्तुं सम्पर्ककार्यक्रमान् आरभ्य सामाजिक सौहार्दस्य कृते कार्यं करिष्यति। बेंगलुरु नगरे संजातायां व्याख्यानमालायां संघस्य 100 वर्षाणां यात्रा नवक्षितिज इति विषयमधिकृत्य श्रीमोहन भागवतः प्रोक्तवान् यत् 1785-तमे वर्षे स्वतन्त्रतायाः प्रथमयुद्धस्य काले हिन्दू मुस्लिम च द्वयोः अपि ब्रिटिश शासनात् मुक्तिं प्राप्तुम् एकत्रिताः अभवन्। सः अवदत् यत् आरएसएस इति संस्था सद्भावनाकार्यस्य अन्तर्गतं जातिगत नेतृभिः धार्मिकसम्प्रदायस्य प्रमुखैः च सह सम्पर्कं करिष्यति। गुजरात आतंकवाद निरोधक दलेन अद्य गांधीनगरस्य अडालज क्षेत्रात् 3 संदिग्ध आतंकवादिनः निगडिताः। प्रारम्भिक अनुसन्धानेन विज्ञातं यत् एते 3 आतंकवादिनः आईएसआईएस संगठनेन सह सम्बद्धाः आसन्। निगृहीतानाम् आतंकवादिनां समीपतः शस्त्राणि अपि अधिकृतानि। एते 3 आतंकवादिनः देशस्य विभिन्नेषु भागेषु आक्रमणस्य षड्यन्त्रं कुर्वन्तः आसन्। आतंकवाद निरोधक दलम् एटीएस इति एतेभ्यः आतंकवादिभ्यः परिपृच्छां कृत्वा अग्रे अन्वेषणं कुर्वदस्ति। भारतीय वायुसेनायाः पूर्वी वायुविभागेन अद्य स्वस्य 93तमस्य वार्षिकोत्सवस्य उपलक्ष्ये गुवाहाटी नगरे ब्रह्मपुत्रनद्याः उपरि एकं भव्यं विमानप्रदर्शनं कृतं। प्रथमतया पूर्णमानेन आयोजिते अस्मिन् वायुप्रदर्शने भारतीय वायुसेना ब्रह्मपुत्रनद्याः उपरि स्थिते लाचितघट्टे 25 संरचनासु 75 विमानानां सहैव उदग्रयानानां च प्रदर्शनम् अकरोत्। अस्मिन् वर्षे वायुसेना दिवस समारोहः अचूक अभेद्य सटीक इति विषयवस्तुनः उपरि केन्द्रितम् आसीत्। एतत् तावत् वायुसेनायाः परिचालनक्षमतायाः आनुकूल्यस्य प्रतीकम् अस्ति। अस्मिन् अवसरे असम राज्यस्य राज्यपालः लक्ष्मणप्रसाद आचार्यः, मुख्यमन्त्री हिमन्त बिस्वा शर्मा सहैव एयर चीफ मार्शल अमरप्रीत सिंह इत्येते उपस्थिताः आसन्। उपराष्ट्रपति सीपी राधाकृष्णन् इत्येषः जैनदर्शनस्य योगदानं प्रकाशयन् प्रोक्तवान् यत् एतत् भारतस्य आध्यात्मिकयात्रायाः धरोहरस्य च अभिन्नः भागः वर्तते। सः अद्य कर्णाटकराज्यस्य हसनजनपदस्य श्रवणबेलगोला नगरे जैन आचार्यस्य शान्तिसागरमहाराज्ञः स्मृतौ आयोजिते एकस्मिन् कार्यक्रमे वदन् आसीत्। सः जैनदर्शनस्य अहिंसा, संयमः, त्यागः चेत्यादीनां सिद्धान्तानां महत्त्वं सबलं प्रतिपादितम्। भारतीय ऋतुविज्ञान विभागेन आगामी 3 दिवसं यावत् मध्यप्रदेश, छत्तीसगढ़, झारखण्डेषु शीतलहर्याः प्रभावः भविष्यतीति अनुमानितम्। पूर्वीय राजस्थाने अद्यापि एतादृशी एव स्थितिः भविष्यति। आगामिषु 2-3 दिवसेषु पूर्वोत्तरभारते 2-3 डिग्री सेल्सियस् मितं न्यूनता संभाव्यते। ऋतुविभागेन अद्य तमिलनाडुराज्ये, केरले, माहे च अतिवृष्टेः अपि भविष्यवाणी कृता अस्ति। प्रधानमन्त्री नरेन्द्र मोदी पूर्वोत्तरक्षेत्र विकास मन्त्रिणः ज्योतिरादित्य सिन्धिया इत्यस्य लेखं प्रकाशितवान्, यस्मिन् पूर्वोत्तरक्षेत्रम् अष्टलक्ष्मीत्वेन वर्णितम् आसीत्। एकस्मिन् सामाजिकसञ्जालीयपटले प्रधानमन्त्री अवदत् यत् असौ लेखः ज्ञापयति यत् कथम् एतत् क्षेत्रं दक्षिणपूर्व एशियायाः कृते भारतस्य प्राकृतिकप्रवेशद्वारम् अस्ति इति वार्ता।